महिम्नः पारन्ते परमविदुषो यद्यसदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयिगिरः अथा वाच्यः सर्वस्वमतिपरिणामावधिगृणन् ममाप्येषत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमावाङ्मनसयोः कितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति नमनः कस्य न वचः मधुस्फीतावाचः परमममृतं निर्मितवतः तव ब्रह्मन् वागपि सुरगुरोर्विस्मयपदम् ममत्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन्पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यञ्जत्तज्जगदुदज रक्षाप्रलयकृत् त्रजीवस्तु व्यस्तं तिसृषु गुणभिन्ना सुतनुषु विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः <�ीज़ी> किमीहः किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारोधाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्यनवसरदुस्थोहतधियः कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयवन्तोऽपि जगताम् अधिष्ठातारङ्किं भवविधिरणादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरतयिमे त्रयीसाङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यादृजुकुटिलनापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षः परशुरजिनं भस्मफणिनः कपालं चेति यत्तव वरदतन्त्रोपकरणम् सुरास्तान्ता वृद्धिं दधति तु भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदम् परोद्ध्रव्याद्ध्रव्ये जगति गदतिव्यस्तविषये समस्तेऽप्येतस्मिन्पुरमथनतैर्विस्मित इव स्तुवञ्जिह्रेमि इव न खलु ननुधृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरथः परिच्छेत्तुं यातावनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भक्तिश्रद्धाभरगुरुगृणद्भ्यां गिरिशयतु स्वयन्तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्यत्रिभुवनमवैरव्यतिरकं दशास्यो यद्बाहो न भृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदम् अमुष्यत्वत्सेवासमधिगतसारम्भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा मुह्यति खलः यदृद्धिं सुत्राम्नो वरदपरमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयत्रिभुवनः न तच्छित्रं तस्मिन्वरिवसितरित्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः सकल्माशः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्नीषत्वामितरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मान हि व परिभवः महीपादाघाताद्व्रजति सहसा संशयपदम् पदं, पदं विष्णोर्भ्रां मुहूर्दौर्दौस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्षायैत्वं नटसि ननु वामैव वा विभुता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमित्यनेनैवोन्नेयं धृतमहिमदिव्यन्तवपुः रथः क्षोणीयन्त शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिश्चरजिति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुधियः हरिस्ते साहस्रं पदयोः यदेको नेतस्मिन्निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणाम्रक्षायैत्रिपुरहरजागर्ति जगताम् क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमताम् क्व कर्म फलति पुरुषाराधनमृते अतस्त्वाम् सम्प्रेक्ष्य क्रतुषु फलदा न प्रतिभुवम् श्रुतौ श्रद्धाम् बद्ध्वा दृढपरिकरः कर्म क्रिया दक्षो दक्षः क्रतुपतिरधीशस्तनुभृताम् ऋषीणामार्त्विज्यं शरणदसदस्यास्सुरगणाः क्रतुभ्रेशस्पत्तः क्रतुफलभिधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विधुरमभिचाराय हिमखाः प्रजानाथन्नाथ प्रसभमभिकं स्वान्दुहितरम् गतं रोहिद्भूतां रिरमयुषु मृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसाधृतधनुषमन्नाय पुरः प्लुष्टं दृष्ट्वा पुरमधनपुष्पायुधमपि यदि स्त्रैनं देवी यमनिरतदेहार्धघटनादवैति त्वा बतवरदमुग्धायुवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचाः सहचराः चिताभस्मालेपः स्रगपि नृकरोटीपरिकरः अमङ्गल्यं शीलं तव भवतु नामैव अखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनःप्रत्यक्चित्ते सविधमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं ह्रद इव निमज्जामृतमये दधञ्चन्तस्तत्त्वं किमपि यमिनस्तत्किलभवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहः त्वमापस्त्वं व्योमत्वमुधरणिरात्मा त्वमिति च त्वयि परिणता बिभ्रति गिरं न वयमिह तु भवसि त्रयी तिस्रो वृत्तीस्त्रिभुवनमधोत्रीनपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्न विकृति तुरीयन्ते धामध्वनिभिरवरुन्धानमणुभिः समस्तम् व्यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोऽग्रसहमहांस्तथाभीमेषानाविति यदभिधानाष्टकमिदम् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरिषिय त्रिनय नजविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यं क्व क्वच क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितमममन्दीकृत्य मां चरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात्कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनीपत्रमुर्वी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारन्नयाति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौळेः ग्रथित गुण महिम्नो निर्गुणस्येश्वर से सकल गण वरिष्ठ पुष्पदंताभिधान रुचिम लघुवृत्त स्त्रोत्र में तकार अहरहरणव्यम धूर्जटे स्त्रोत्र ततु तु पठति परम भक्त शुद्धचिपुमा सभवती शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरथनायुः पुत्रवान्कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरास्तुतिः स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वङ्गुरोः परम् दीक्षादानं तपस्तीर्थम् ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम् कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषातु स्तवनमिदमकार्षीद्दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रम् पुण्यं गन्धर्वभाषितम् अनौपम्यम् मनोहारि शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे शिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः श्रीपुष्पदन्तविरचितं श्रीशिवमहिं न स्तोत्रं नमः पार्वतीपतये हर हर महादेव